अथ श्रीनरसिंहस्तोत्रम्। उग्रलक्ष्मीनृसिंहत्वमुग्रैनः प्रेरकान् प्रति उग्रो भव कुरुष्वोग्रम् मामप्युग्रानरीन् प्रति। वीरलक्ष्मीनृसिंहत्वम् ब्रह्मवाय्वादिवीरवन् वीरम् माम् कुरु वीरेश सर्वकार्येषु सर्वदा। महाविष्णो नृसिंहत्वम् निस्सीमबलसौख्यक सर्वचेष्टक विश्वात्मन् सर्वोत्सवगतो भव। ज्वलन् लक्ष्मी नृसिंहत्वम् ज्वलदर्कादिसंस्थित ज्वालयाघानि सर्वाणि तेजोयुक्तम् च माम् कुरु। सर्वतोमुखसिंहास्य सर्वत्रावस्थितानन सर्वतोमुखनिर्वाणसाधनानि प्रकारय। सर्वोत्तमनृसिंहत्वम् दुर्बलम् सबलम् कुरु। स्वभक्तजनसङ्घे मामुत्तमम् कुरु दुष्टहन्। भीषणात्मन् नृसिंहत्वम् दुर्गाराधितपद्वय भयकृद्भयहारिन् भो संसारभयनुद्भव। भद्रलक्ष्मी नृसिंहत्वम् भद्रमोक्षप्रदो भव। अभद्रम् नाशयास्माकम् कामक्रोधादिरूपकम्। मृत्युमृत्यो नृसिंहत्वम् विष्णुविस्मरणात्मकम्। मृत्युम् निवार्य देहि त्वम् विष्णुस्मरणजीवनम्। नमाम्यहम् नमामिनं नमामि भक्तिशुद्धये नमामि शास्त्रवित्तये नमामि दासदासकः। सर्वाहेय नृसिंहत्वम् नमां जहिहि नित्यक अचिन्त्यानन्तविभव भक्ताहेयं च मां कुरु। इति श्रीसत्यात्मतीर्थविरचितम् श्रीनरसिंहमन्त्रव्याख्यानात्मकम् श्रीनरसिंहस्तोत्रम्।